देवी सुभगा जजाना सान आगन वर्चसा संविधाना श्यारा जन्ये जन्दुभावा जदाजाम अश्वस्य क्रंजे पुरुषस्य माजौ इन्द्रय्या देवी सुभगा जजाना सान आगन वर्चसा संविधाना श्या हस्तिनि द्वीपिनि जाहिरण्ये विशिरश्वेषु पुरुषेषु गोषु इन्द्रय्या देवी सुभगा जजाना सान आगन वर्चसा संविधाना रथे अक्षेषु वृषभस्य वाजे वाते वर्जन्ये वरुणस्य शुष्मे। स्वराणसी इन्द्राजत्वा तेजस्वदे तेजस्वन्दग्गुश्रीणाभी इन्द्राजत्वौजस्वद ओजस्वन्दग्गुश्रीणाभी इन्द्राजत्वा पयस्वदे पयस्वन्दग्गुश्रीणाभी इन्द्राजत्वा युष्मद आयुष्मन्दग्गुश्रीणाभी तेजोसी तत्ते प्रयच्छामि तेजस्वरस्तु मे मुखम् तेजस्वच्छिरो अस्तु मे तेजस्वान् विश्वर प्रत्यङ् तेजसा संविवृद्धिमान् ओजोसि तत्ते प्रयच्छामि ओजस्वरस्तु मे मुखम् ओजस्वच्छिरो अस्तु मे ओजस्वान् विश्वर प्रत्यङ् ओजसा संविवृद्धिमान् पयोसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विश्वद प्रत्यङ् आयुषा संविवृद्धिमान् इममग्न आयुषे वर्चसे कृधि प्रियगुं वेतो वरुण सोमराजन् माते वास्मादिते शर्म यच्छ विश्वे देवा जरदश्चिर्यथा सत् आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वाचो मनोजवाः यतः क्षरन्ति सिन्धवः तासां त्वा सर्वासागुं च अभिषिञ्जामि वर्चसा समुद्र इवासि गम्भना सोम इवाश्चदाभ्यः अग्निरिव विश्वर प्रत्यङ् सूर्य इव ज्योतिषा विभुः अपायो द्रवणे रसः तमहमस्मा आमुष्या जनाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मोरसः तमहमस्मा आमुष्या जनाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः महमस्वामुष्याजनाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयोरसः तमहमस्वामुष्याजनाय आयुषे दीर्घायत्वाय गृह्णामि इन्द्रं वो विश्वरस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रन्नरो नेमधिताः वन्दे यत्पार्य जुनजतेधियस्ताः सूरोनुजाता सवधश्च कान आगोमनिव्रजे भज त्वन्नः इन्द्रियाणि शतक्रतो जाते जनेषु पञ्चसु इन्द्रतानिद आवृणे अनुदेदायि मह इन्द्रियाय सत्रा ते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसः इदत्रेन्द्रदेवेभिरनुदे नृषक्ये आयस्मिन् सप्तवसवास्तिष्ठन्ति
ऋषिर्हदीर्घश्रुत्तम इन्द्रस्य घर्मो अतिथिः आमासु पक्वमैरज आसूर्यगुम् रोहयोधिवी घर्मन्न सावन्धवदासु वृत्तिभिर्जुष्टम् गिर्वणसे गिरः इन्द्रमिद्गाधिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रम् वाणीरणोषत गायुन्दित्वा गायत्रिणोऽर्चन्यर्कमर्किणः ब्रह्माणस्त्वासत क्रत उद्वगंसिनिभये मिरे अगोहोमुचे प्रभरे मामनीजामोरिष्ठता वन्ने सुमतिम् गृणानाः इदमिन्द्रप्रति हव्यम् गृभाय सत्याः सन्तु यजमानस्य कामाः विवेदयन्माधिषणा यजानस्तवै पुरापार्यादिन्द्रमह्नः अगोहसो यत्र बीपरज्यथानानावेभयान्तमुभये हवन्ते प्रथम्बाजम् प्रथममध्वराणामगोहोमुजम् मृडभम् यज्ञयानाम् अपान्नपादवस्मिना हयन्तमस्मिन्नर इन्द्रियम् धत्तमोजः विन इन्द्रमिथो जिहिनी जायच्छ मृदन्यतः अधस्पदन्तमीम् कृधियो अस्माकम् अभिदासति इन्द्रक्षत्रमभिवाममोजो जायध वृडभजर्गणीना अपानुधो जनममित्रयन्तमुरुन्देवेभ्यो अकृणोर्लोकम् मृगान् भीमकुचरो गिरिष्ठा परावत जगामा परस्याः सृगकुंसकुंसाय पविमिन्द्र दिग्मम् विशत्रून्दस्व विशत्रोन्मृधोनदविवृत्रस्य हनूरुज विमन्युमिन्द्रभामितो मित्रस्याभिदासतः त्रातारमिन्द्रमवितारमिन्द्रगुम्हवे हवे सुहवगुम् शूरमिन्द्रम् कुबेरुशक्रम् पुरोहतमिन्द्रग्स्वस्तिनो मघवाधात्मिन्द्रः मादे अस्यागुं सहसावन्परिष्टावगाय भूमहरिव परादै त्रायस्वनो वृकेभिर्वरोधैस्तव प्रियादस्वरुणस्याम अनवस्ते रथमस्त्वाय दक्षन्वष्टा वज्रम् बृहोद युवन्तम् ब्रह्माण इन्द्रम् महयन्तो अर्कैरवर्धयन्नः येहन्तवाउ ृग्नेयत्ते वृषणो अर्कमर्चानिन्द्रक्रावाणो हरिः सजोषाः अनस्वसूजे पवयो रथा इन्द्रे अभ्यवर्तन् तदस्योन् प्राब्जे भाग्यलक्ष्मेः करतलकमले सर्वदा दानलक्ष्मेः दोर्दण्डे वीरलक्ष्मेः हृदय सरसिजे भूतकारुण्यलक्ष्मेः खड्गाग्रे सौर्यलक्ष्मेः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मेः सर्वाङ्गे सौम्यलक्ष्मेः मयितु विजयताम् सर्वसाम्राज्यलक्ष्मेः ईशानाञ्जगतोऽस्य वेङ्गणपतेर्विष्णोः परम् प्रेयसे तद्वक्षस्थरनित्यवासरसिका तत्क्षान्तिनम् वर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगा पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम् श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्गडनिवासाय श्रीनिवासाय मङ्गलम्
ವಿಭವಮುನೇಡು ವೀಡೆ ಮೂಲಿಂದರು ವಿಭವಮುನೇಡು ಆಡರು ಪಾಡರು ಅಪ್ಸರು ಗಣಮು ವೀಡೆ ಮೂಲಿಂದರು ವಿಭವಮುನೇಡು ಆಡರು ಪಾಡರು ಅಪ್ಸರು ಗಣಮು ಸರ್.